प्रिय द्रष्टारः ओडिशा राज्य मुक्त विश्वविद्यालय पठ्यतः स्वागतं सुअभिनन्दनं च। अहं प्रताप कुमार मिहिर ओडिशा राज्य मुक्त विश्वविद्यालये प्रचल्यमानयोः एमए इन संस्कृत एवं च सर्टिफिकेट इन संस्कृत कार्यक्रमयोः संयोजको अस्मि। ओडिशा राज्य मुक्त विश्वविद्यालयस्य भव्य तथा विशिष्ट शिक्षार्थी रूपेण योगदानार्थं भवतां कृते सुसमीचीनां सूचनां इमां विज्ञापयामि। समग्र उड़ीसा राज्यस्य उपरि विश्वविद्यालयस्य अस्य न्यायाधिकारस्य सीमा स्थिरीकृता अस्ति। अपि च राज्यस्य प्रत्येकस्यामपि जिल्लायाम् अस्य स्वाध्यायकेन्द्राणि तथा पठनकेन्द्राणि संस्थापितानि वर्तन्ते। यत् सम्प्रति भवतां स्क्रीन् उपरि दृश्यमानम् अस्ति कुत्र तावत् अस्य पठनकेन्द्राणि सन्ति। अस्माकं कार्यक्रमः विश्वविद्यालय अनुदान आयोगेन नाम UGC द्वारा स्वीकृतिर्प्राप्ताः सन्ति। पुनश्च गृहे तथा स्वपठनार्थं पाठ्य सामग्री अपि प्रदीयते। इतोपि शिक्षार्थिनां सौविध्यार्थं कक्षाः प्रचलिताः भवन्ति। कार्यक्रमस्य इदं तावत् वैशिष्ट्यं यत् कार्यक्रमस्य समापनार्थं न्यूनतम तथा अधिकतमत्वेन समयावधेः भागद्वयं कृतं। भवतां उच्चशिक्षाप्राप्त्यर्थं तथा सामाजिक समुपलब्धि ज्ञानार्थं शिक्षा प्रणाली इयं नितरामेव काम्या इति मे मतिः। सम्प्रति अहं MA इन संस्कृत कार्यक्रमस्य विषये सूचनां प्रददामि। अयं तावत् स्नातकोत्तर कार्यक्रमः। यः विश्वविद्यालयस्य विविध स्वाध्यायकेन्द्रेषु समुपलभ्यते। अस्य कार्यक्रमस्य कृते देयराशिः 5,000 रूप्यकाणि इति वार्षिकरूपेण सुनिर्दिष्टा अस्ति। परन्तु पाठ्यान्तर्गतविषयाः सामासिकप्रणाल्या एव निबद्धा तथा संयोजिता। सामासिकप्रणाल्या एव परीक्षा दातव्या भवति। या परीक्षा प्रत्येकस्मिन् वर्षे जून् तथा डिसेम्बर् मासयोः अनुष्ठीयते। प्रत्येकस्यां षण्मासिक्यां 16 क्रेडिट्स् पाठ्यक्रमाः समुपलब्धाः वर्तन्ते। प्रत्येकस्मिन् पाठ्यक्रमे अन्तस्थमूल्याङ्कनरूपेण असैन्मेण्ट्स् निर्धारिताः सन्ति। असैन्मेण्ट्स् वेटेज् तावत् 25% एवं च टर्म् एण्ड् एक्सामिनेशन् वेटेज् तावत् 75%। पाठ्यसामग्र्याः निर्देशानुसारं भवन्तः असैन्मेण्ट्स् लिखिष्यन्ति। परन्तु समयसरण्यानुसारं परीक्षार्थं तथा अध्यापकैः एवं च इतरछात्रैः सह संवादार्थं भवन्तः केवलं रविवासरे पठनकेन्द्रं प्रति समागमिष्यन्ति। यद्यपि कक्षायां स्वोपस्थितिः अनिवार्या नास्ति तथापि सञ्चलितकक्षासु योगदाने उपकृताः भविष्यन्ति इति नास्ति अत्र सन्देहस्य अवकाशः। विश्वविद्यालये अस्मिन् योगदानार्थम् ओरिजिनल् SLC अथवा CLC, ओरिजिनल् मार्क्शीट् तथा माइग्रेशन् आदि प्रमाणपत्राणि न अपेक्षितानि। परन्तु एडमिशन् समये एतेषां प्रमाणपत्राणां संस्थापनं करणीयम्। कृपया मनसि एतत् स्थापयन्तु यत् भारतसर्वकारस्य तथा ओडिशासर्वकारस्य नियमानुसारं ST, SC तथा OBC विद्यार्थिनां मूल्यसम्पत्तिः तथा छात्रवृत्तिः विधास्यते। यस्मिन् कार्यक्रमे भवन्तः एडमिशन् स्वीकर्तुम् इच्छन्ति तत्र परीक्षायाः सन्नद्धार्थं दीयमाना पाठ्यसामग्री पर्याप्ता भविष्यति। पाठ्यसामग्री अतीव सरलभाषया
तथा विषयाभि संबंध चलचित्रपटेन सन्निकृष्टरीत्या लिखिता अस्ति। www.osou.ac.in वेबसाइट, OSOU मोबाइल ऐप तथा भिन्न सोशल मीडिया माध्यमेन भवद्भिः विविध प्रकारकाः सहायकाः सम्प्राप्स्यन्ते। भवतां नानाविध जिज्ञासायाः दूरीकरणं अधिकाधिकतया स्टडी सेंटर तथा रीजनल सेंटर माध्यमेन भवितुम् अर्हति। विश्वविद्यालये अस्मिन् पठित्वा भवन्तः अवश्यमेव प्रीतः भविष्यन्ति इति निश्चितो अहम्। इतोपि कस्यापि कार्यक्रमस्य विषये ज्ञातुम् इच्छन्ति चेत् विना द्वन्द्वेन ईमेल तथा मोबाइल माध्यमेन मया साकं कण्टाक्ट् कर्तुं शक्नुवन्ति। कार्यक्रमे अस्मिन् योगदानाय सिद्धहस्तानां शिक्षार्थिनां कृते मत्पक्षतः हार्दः शुभाशयाः। धन्यवादः।